तस्मिन् विप्रकृताः काले तारकेण दिवौकसः तुरासाहं पुरोधाय धाम स्वायंभुवं ययुः। तस्मिन्निति तस्मिन् काले पार्वती शुश्रूषा काले तारकेण तारकनाम्ना वज्रनखपुत्रेण केनचित् असुरेण विप्रकृताः उपप्लुताः दिवम् ओकः स्थानम् येषान्ते दिवौकसः देवाः दिवम् स्वर्गेऽन्तरिक्षे च इति विश्वः द्यौः ओक इति पक्षे पृषोदरादित्वात् साधुः तुरम् त्वरितम् साहयति अभिभवतीति तुराशाट् साहयतेः चौरादिकात् क्विप् न हि वृतिवृषि इत्यादिना पूर्वपदस्य दीर्घः प्रकृतिग्रहणे प्रातिपदिकस्यापि ग्रहणात् मुग्धबोधकारस्तु तुराशब्दः ताबन्त इत्याचष्टे तम् तुरासाहम् देवेन्द्रम् अजादिषु साड्रूपत्वाभावात् सहेस्साडस्सः इति षत्वम् न भवति पुरोधाय पुरस्कृत्य स्वयंभुवः ब्रह्मणः इदम् स्वायंभुवम् संज्ञापूर्वक विधेः अनित्यत्वात् ओर्गुणः इति गुणो न धाम स्थानम् ययुः ब्रह्मलोकम् जग्मुः इत्यर्थः। तेषाम् आविरभूत् ब्रह्मा परिम्लानमुखश्रियाम् सरसाम् सुप्तपद्मानाम् प्रातर्दीधितिमानिव। तेषामिति परिम्लानमुखश्रियाम् परिम्लाना परिक्षीणा मुखश्रीः मुखकान्तिः येषाम् तथोक्तानाम् तेषाम् देवानाम् ब्रह्मा सुप्तपद्मानाम् मुकुलितारविन्दानाम् सरसाम् प्रातः दीधितिमान् सूर्यः इव आविरभूत् प्रकाशोऽभूदित्यर्थः। प्रकाशे प्रादुराविस्यात् इत्यमरः सूर्योपमानेन तेषाम् म्लानिहरणत्वम् सूचितम् अत्र उपमालङ्कारः तल्लक्षणम् तु स्वतः सिद्धेन भिन्नेन सम्मतेन च धर्मतः साम्यमन्येन वर्ण्यस्य वाच्यम् चैकपदोपमा इति। अथ सर्वस्य धातारम् ते सर्वे सर्वतोमुखम् वागीशम् वाग्भिरर्थ्याभिः प्रणिपत्योपतस्थिरे। अथेति अथ आविर्भावानन्तरम् सर्वे ते देवाः सर्वतः समन्ततः मुखानि यस्य तम् सर्वतोमुखम् चतुर्मुखमित्यर्थः। वागीशम् वाचाम् विद्यानाम् ईशम् सर्वस्य जगतः धातारम् स्रष्टारम् ब्रह्माणम् प्रणिपत्य नमस्कृत्य अर्थात् अनपेताभिः अर्थ्याभिः अर्थयुक्ताभिः इत्यर्थः। धर्मपथ्यर्थन्यायादनपेते इति यत्प्रत्ययः वाग्भिः उपतस्थिरे तुष्टुवुरित्यर्थः। उपाद्देवपूजा संगतिकरण मित्रकरण पथिष्विति वक्तव्यम् इत्यात्मनेपदम्। स्तुतिप्रकारमाह नमः इत्यादिभिः 12 श्लोकैः। नमस्त्रिमूर्तये तुभ्यम् प्राक्सृष्टेः केवलात्मने गुणत्रयविभागाय पश्चाद्भेदमुपेयुषे। नम इति हे भगवन् इत्यध्याहार्य व्याख्येयम्। सृष्टेः प्राक्
अन्यारात् इत्यादिना ऐचूत्तरपदयोगे पञ्चमी। केवलात्मने एकरूपाय आत्मा वा इदमेक एव अग्र आसीत् इति श्रुतेः। निर्णीते केवलमिति त्रिलिङ्गम् त्वेककृष्णयोः इत्यमरः। पश्चात् सृष्टिप्रवृत्तिकाले विभज्यते अनेनेति विभागः। गुणानाम् सत्त्वादीनाम् त्रयमेव विभागो यस्य तस्मै। गुणाः सत्त्वम् रजस्तमः इत्यमरः। भेदम् उपाधिम् स्रष्टृत्वादिकमित्यर्थः। उपेयुषे प्राप्तवते उपेयिवा ननाश्वाननूचानश्च इति निपातः। अत एव त्रिमूर्तये ब्रह्मविष्णुरुद्ररूपिणे तुभ्यम् नमः। नमस्वस्तीत्यादिना चतुर्थी। उक्तम् च नमो रजोजुषे सृष्टौ स्थितौ सत्त्वमयाय च तमोरूपाय संहारे त्रिरूपाय स्वयंभुवे इति। यदमोघमपामन्तः उक्तम् बीजमज त्वया अतश्चराचरम् विश्वम् प्रभवस्तस्य गीयसे। यदिति न जायत इत्यजः। हे अज अपाम् जलानाम् अन्तः त्वया यत् अमोघम् अवन्ध्यम् बीजम् वीर्यम् उक्तम् निक्षिप्तम् मुक्तम् इति पाठे विसृष्टमित्यर्थः। शुक्रम् तेजो रेतसी च बीजवीर्येन्द्रियाणि च इत्यमरः। अतः ते बीजात् चराचरम् स्थावरजङ्गमात्मकम् समाहारे द्वन्द्वैकवद्भावः। विश्वम् जगत् उत्पन्नमिति शेषः। तस्य विश्वस्य प्रभवति अस्मादिति प्रभवः कारणम् गीयसे। अदश्चराचरम् विश्वम् प्रसवस्तस्य गीयते इति पाठे अद इदम् चराचरम् विश्वम् तस्य बीजस्य प्रसवो गीयते। लोक इति शेषः। अत्र मनुः अपयेव ससर्जादौ तासु वीर्यमवासृजत् तदण्डमभवद्धैमम् सहस्रांशु समप्रभम् इति। तिसृभिस्त्वम् अवस्थाभिः महिमानमुदीरयन् प्रलयस्थितिसर्गाणाम् एकः कारणताम् गतः। तिसृभिरिति एकः सृष्टेः प्राक् केवलः त्वम् तिसृभिः अवस्थाभिः त्रैगुण्यमयीभिः हरिहरब्रह्मस्वरूपाभिः महिमानम् निजशक्तिम् उदीरयन् जृम्भयन् प्रलयस्थिति सर्गाणाम् अन्तःस्थित्युत्पत्तीनाम् कारणताम् गतः। इदम् पश्चाद्भेदमुपेयुषे इत्यस्य विवरणम् अतो न गतार्थत्वदोषः। स्त्रीपुंसावात्मभागौ ते भिन्नमूर्तेः सिसृक्षया प्रसूतिभाजः सर्गस्य तावेव पितरौ स्मृतौ। स्त्रीपुंसाविति स्त्री च पुमांश्च स्त्रीपुंसौ अचतुर इत्यादिना अच्प्रत्ययान्तो निपातः। सिसृक्षया स्रष्टुमिच्छया भिन्नमूर्तेः द्विधाकृतविग्रहस्य ते तव आत्मनः देहस्य भागौ आत्मभागौ। आत्मा जीवे धृतौ देहे स्वभावे परमात्मनि इति विश्वः। तावेव भागौ प्रसृतिभाजः उत्पत्तिभाजः। सृज्यत इति सर्गः तस्य निजसृष्टेः इत्यर्थः। माता च पिता च पितरौ पितामात्रा इत्येकशेषः। स्मृतौ वृद्धैः इति शेषः। द्विधा कृत्वात्मनो देहम् अर्धेन पुरुषोऽभवत् अर्धेन नारी तस्यां सह विराजमसृजत्प्रभुः इति।
स्वकालपरिमाणेन व्यस्तरात्रिन्दिवस्यते यौ तु स्वप्नावबोधौ तौ भूतानां प्रलयोदयौ। स्वकालेति स्वकालस्य परिमाणेन चतुर्युगसहस्राणि ब्रह्मणो दिनमुच्यते इत्युक्तरूपेण व्यस्तं विभक्तं रात्रिन्दिवं रात्र्यहनि यस्य तस्य। यद्यपि अचतुर इत्यादिसूत्रेण रात्रौ च दिवा च रात्रिन्दिवमिति सप्तम्यर्थे वृत्तौ द्वन्द्व इत्युक्तम्, तथापि दोषामन्यमः दिवामन्या रात्रिः इत्यादौ इव अत्रापि प्रातिपदिकार्थवृत्तित्वम् कथञ्चित् प्रयोगबलात् आश्रयणीयम्। ते तव यौ तु स्वप्नावबोधौ तावेव भूतानां प्रलयोदयौ संहारसृष्टी यदाहुः। यदा स देवो जागर्ति तदैव चेष्टते जगत्, यदा स्वपिति शान्तात्मा तदा सर्वम् प्रलीयते इति। एतच्च दैनन्दिनसृष्टिप्रलयाभिप्रायकम् महाप्रलयस्य ब्रह्मणो वर्षशतान्ते भावित्वात्। जगद्योनिः अयोनिस्त्वम् जगदन्तो निरन्तकः जगदादिः अनादिस्त्वम् जगदीशो निरीश्वरः। जगदिति हे भगवन् त्वम् जगद्योनिः जगत्कारणम् स्वयम् अयोनिः अनादित्वात् अकारणकः त्वम् अन्तयतीत्यन्तः पचाद्यच्। जगतः अन्तः जगत्संहर्ता स्वयम् निरन्तको नित्यत्वात् अन्तरहितः। त्वम् जगताम् आदिः जगदादिः सृष्टेः प्रागपि सन्नित्यर्थः। अत एव त्वम् अनादिः आदिरहितः। त्वम् जगताम् ईशः नियन्ता स्वयम् निरीश्वरः। अनियम्य इत्यर्थः। यतो वा इमानि भूतानि जायन्ते इत्यादि श्रुतिरेवात्र प्रमाणम्। अत्र अयोनिरित्यादौ नै तत्पुरुषाश्रयणे विरोधः। बहुव्रीहिणा तु तत्परिहार इति विरोधाभासालङ्कारः। यथाहुः विरोधे तु विरोधाभासः इति। आत्मानमात्मना वेत्सि सृजस्यात्मानमात्मना आत्मना कृतिना च त्वम् आत्मन्येव प्रलीयसे। आत्मानमिति हे भगवन् त्वम् आत्मानम् लोकानुग्रहार्थम् ब्रह्मरूपेण उत्पिपादयिषितम् स्वस्वरूपम् आत्मनैव वेत्सि जानासि। सर्वापि क्रिया कर्तव्यार्थज्ञानपूर्विकेति भावः। तथा आत्मानम् आत्मनैव आत्मन्येवेति अत्रापि सम्बध्यते। स्वस्मिन्नेव सृजसि अधिष्ठानमपि स्वयमेवेत्यर्थः। स्वे महिम्नि प्रतिष्ठितम् इति श्रुतेः। कृतिना समर्थेन इदम् सर्वत्र सम्बध्यते। आत्मना स्वेनैव आत्मन्येव प्रलीयसे स्वस्मिन्नेव प्रलीनो भवसि। लीयतेः दैवादिकात् कर्तरि लट् प्रकृत्यादिभ्य उपसङ्ख्यानम् इति वार्तिकात् सर्वत्र आत्मनेति तृतीया। न हि ते प्रपञ्चस्येव ज्ञानोत्पत्तिलयेषु परापेक्षेति फलितार्थः। द्रवः सङ्घातकठिनः स्थूलः सूक्ष्मो लघुर्गुरुः व्यक्तः व्यक्तेतरश्चासि
प्राकाम्यं ते विभूतिषु। द्रव इति त्वमित्यनुषज्यते। हे भगवन्, त्वं द्रवः सरित्समुद्रादिवद् रसात्मकोऽसि। सङ्घातेन निबिडसंयोगेन कठिनः महीधरादिवत्। स्थूलः इन्द्रियग्रहणयोग्यः घटादिवत्। सूक्ष्मः अतीन्द्रियः परमाण्वादिवत्। लघुः उत्पतनयोग्यः तूलादिवत्। गुरुः हेमाद्रिवत् अचलनीयः। व्यक्तः कार्यरूपोऽसि। व्यक्तेतरः कारणरूपश्चासि। एवं विभूतिषु अणिमादिषु ते तव प्रकामस्य भावः प्राकाम्यं यथाकामत्वम्। उद्घातः प्रणवो यासाम् न्यायैस्त्रिभिरुदीरणम्। कर्म यज्ञः फलं स्वर्गः तासाम् त्वम् प्रभवो गिराम्। उद्घात इति हे भगवन्, यासाम् गिराम् वाचाम् उद्घातः उपक्रमः प्रणवः ओङ्कारात्मकः। ओङ्कारप्रणवौ समौ इति। स्यादभ्यादानमुद्घात आरम्भः इति च अमरः। इदम् उपसंहारस्यापि उपलक्षणम्। ब्रह्मणः प्रणवम् कुर्यात् आदावन्ते च सर्वतः। दहत्येनः कृतम् पूर्वम् परस्ताच्च विशेषतः इति निरुक्तपरिशिष्टयोः यास्कः। नीयन्ते एभिः अर्थविशेषाः इति न्यायाः स्वराः। उक्तम् च स्वरविशेषादर्थप्रतिपत्तिः इति। यथेन्द्रशत्रुः स्वरतोपराधात् इति। यासाम् गिराम् त्रिभिः न्यायैः उदात्तानुदात्तस्वरितैः स्वरैः उदीरणम् उच्चारणम्। यासाम् कर्म प्रतिपाद्यमित्यर्थः। यज्ञो ज्योतिष्टोमादिः न तु चैत्यवन्दनादिरिति भावः। फलम् स्वर्गः कर्मद्वारेति शेषः। कर्मस्वर्गौ ब्रह्मापवर्गयोः अपि उपलक्षणे। त्वम् तासाम् गिराम् वेदानामित्यर्थः। प्रभवति अस्मादिति प्रभवः कारणम्। प्रणेता स्मर्ता वा मतभेदेन। साङ्ख्यमतेन स्तुवन्ति। त्वाम् आमनन्ति प्रकृतिम् पुरुषार्थप्रवर्तिनीम्। तद्दर्शिनमुदासीनम् त्वामेव पुरुषम् विदुः। त्वामिति हे भगवन्, त्वाम् पुरुषस्य अर्थः भोगापवर्गरूपः तदर्थम् प्रवर्तत इति पुरुषार्थप्रवर्तिनी ताम् प्रकृतिम् त्रैगुण्यात्मकम् मूलकारणम्। प्रकृतिः पञ्चभूतेषु प्रधानम् मूलकारणम् इति यादवः। आमनन्ति कथयन्ति। म्ना अभ्यासे इति धातोः लट् प्राघ्राध्मास्थाम्ना इत्यादिना मनादेशः। प्रकृतिपुरुषभेदाग्रहणात् प्रकृतिपुरुषाभेदव्यपदेशः। त्वामेव ताम् प्रकृतिम् साक्षित्वेन पश्यतीति तद्दर्शिनम् उदासीनम् कूटस्थम् पुरुषम् विदुः विदन्ति। विदो लटो वा इति झेर्जुसादेशः। अजामेकाम् लोहितशुक्लकृष्णाम् इति श्रुतिरत्र प्रमाणम्। त्वम् पितॄणामपि पिता देवानामपि देवता। परतोऽपि परश्चासि विधाता वेधसामपि। त्वमिति हे भगवन्, त्वम् पितॄणाम् अग्निष्वात्तादीनाम् अपि पिता। तेषामपि तर्पणीयः इत्यर्थः। देवानाम् इन्द्रादीनाम् अपि देवता।
तेषामपि यजनीय इत्यर्थः। परतोऽपि परश्चासि सर्वोत्तरोऽसीत्यर्थः। इन्द्रियेभ्यः पराह्यर्थाः अर्थेभ्यश्च परम् मनः मनसश्च परा बुद्धिः बुद्धेरात्मा महान् परः महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परम् किञ्चित् सा काष्ठा सा परा गतिः इति सर्वोत्तरत्वाभिधानात्। वेधसाम् दक्षादीनाम् अपि विधाता स्रष्टा असि। त्वमेव हव्यम् होता च भोज्यम् भोक्ता च शाश्वतः वेद्यम् च वेदिता चासि ध्याता ध्येयम् च यत्परम्। त्वमेवेति शश्वत् सिद्धः शाश्वतः शैशिकः अण्प्रत्ययः। यद्यपि कालाट्ठञ् इति ठयपवादः अत एव सूत्रकारस्यापि प्रयोगः एषाञ्च विरोधः शाश्वतिकः इति। तथापि प्रयोगवशात् साधुरिति वामन इति। शाश्वतः शश्वत् प्रयुक्तः शाश्वतः त्वमेव। हूयते इति हव्यम् हविः आज्यादिकम्। जुहोतीति होता यजमानश्च असि। भोज्यम् अभ्यवहार्यम् अन्नम्। भोज्यम् भक्ष्ये इति निपातनात् कुत्वाभावः। भोक्ता अन्नादश्च असि। वेद्यम् साक्षात् कार्यम् वस्तु वेदिता साक्षात् कर्ता च असि। ध्याता स्मर्ता च। यत्परम् वस्तु ध्येयम् तच्च असि। साक्षात्कार साधनभूत प्रत्यय विशेष प्रवाहो ध्यानम्। इति तेभ्यः स्तुति श्रुत्वा यथार्थाः हृदयङ्गमाः प्रसादाभिमुखो वेधाः प्रत्युवाच दिवौकसः। इतीति वेधाः ब्रह्मा इति तेभ्यः देवेभ्यः। आख्यातोपयोगे इत्यपादानत्वात् पञ्चमी। यथार्थाः सत्याः अत एव हृदयम् गच्छन्तीति हृदयङ्गमाः मनोहराः। खच् प्रकरणे गमेः सुप्युपसङ्ख्यानम् इति खच् प्रत्ययः। अरुर्द्विषदजन्तस्य मुम् इति मुमागमः। स्तुतीः स्तोत्राणि श्रुत्वा प्रसादाभिमुखः अनुग्रहप्रवणः सन् दिवौकसः देवान् प्रत्युवाच। अथ कविराः। पुराणस्य कवेस्तस्य चतुर्मुखसमीरिता प्रवृत्तिरासीच्छब्दानाम् चरितार्था चतुष्टयी। पुराणस्येति द्रव्यगुणक्रियाजातिभेदेन चत्वारः अवयवाः यस्याः इति चतुष्टयी चतुर्विधा। संख्याया अवयवे तयप् इति तयप् टिड्ढाणै द्वयसच् इत्यादिना ङीप्। शब्दानाम् प्रवृत्तिः वैखरी प्रमुखा वाग्वृत्तिः। उक्तम् च वैखरी शब्दनिष्पत्तिः मध्यमा श्रुतिगोचरा द्योतितार्था च पश्यन्ती सूक्ष्मा वागनपायिनी इति। पुराणस्य पुरातनस्य पुरुषोदरादित्वात् साधुः। कवेः कवयितुः तस्य ब्रह्मणः चतुर्भिः मुखैः समीरिता सती। तद्धितार्थ इत्यादिना उत्तरपदसमासः। समाहारे चतुर्मुखीति स्यात्। चरितार्थ अन्वर्थः आसीत्। चतुर्मुखोच्चारणात् चातुर्विध्यम् सफलमासीदित्यर्थः। भगवान् आह। स्वागतम् स्वानधीकारान्
प्रभावैरवलम्ब्य वः युगपद्युगबाहुभ्यः प्राप्तेभ्यः प्राज्यविक्रमाः। स्वागतमिति। हे प्राज्यविक्रमाः प्रभूतपराक्रमाः देवाः, प्राज्यं भूरि प्रभूतं च इति यादवः स्वान् स्वकीयान् अधीकारान् नियोगान् उपसर्गस्य घयि इति वा दीर्घः प्रभावैः सामर्थ्यैः अवलम्ब्य आस्थाय यथाधिकारं स्थित्वापीत्यर्थः। युगपत् समकालं प्राप्तेभ्यः युगपत्प्राप्त्या महत्कार्यम् अनुमीयत इति भावः। युगबाहुभ्यः दीर्घबाहुभ्य इत्यर्थः। आजानुबाहुत्वम् भाग्यलक्षणम्। वः युष्मभ्यम् बहुवचनस्य वस्नसौ इति वसादेशः। कर्मणायमभिप्रैतीत्यत्र कर्मपदेन क्रियाग्रहणात् सम्प्रदानत्वम्। स्वागतम् शोभनम् आगमनम्। काकुरत्र अनुसन्धेया। किमिदं द्युतिमात्मीयाम् न बिभ्रति यथा पुरा हिमक्लिष्टप्रकाशानि ज्योतींषीव मुखानि वः। किमिति वत्साः इत्युत्तरश्लोकीय सम्बोधनम् अत्रापि अनुषञ्जनीयम्। हे वत्साः पुत्रकाः, हिमेन नीहारेण क्लिष्टप्रकाशानि मन्दप्रभाणि ज्योतींषि नक्षत्राणीव। दीप्तिताराहुताशेषु ज्योतिः इति शाश्वतः। वः युष्माकम् मुखानि पुरा यथा पूर्वम् इव आत्मीयाम् द्युतिम् न बिभ्रति। इदम् किम् किन्निबन्धनमित्यर्थः। किमिदमित्यनेन वाक्यार्थः परामृश्यते। उक्तमेव प्रपञ्चयति सप्तभिः श्लोकैः। प्रशमादर्चिषामेतत् अनुद्गीर्णसुरायुधम् वृत्रस्य हन्तुः कुलिशम् कुण्ठिताश्रीवलक्ष्यते। प्रशमादिति अर्चिषाम् तेजसाम् प्रशमात् निर्माणात् अनुद्गीर्ण सुरायुधम् अनुदितचित्रप्रभमित्यर्थः। एतत् वृत्रस्य हन्तुः इन्द्रस्य कुलिशम् वज्रम्। कुण्ठिता आश्रयो यस्य तत् कुण्ठितास्रि। कुण्ठितकोटीव लक्ष्यते दृश्यते। किञ्चायमरिदुर्वारः पाणौ पाशः प्रचेतसः मन्त्रेण हतवीर्यस्य फणिनो दैन्यमाश्रितः। किञ्चेति किञ्च अयम् अरिदुर्वारः रिपुदुष्प्रधर्षः प्रचेतसः वरुणस्य। प्रचेता वरुणः पाशी इत्यमरः। पाणौ पाशः रज्जुः आयुधविशेषः। मन्त्रेण गारुडेन हतवीर्यस्य प्रतिबद्धशक्तेः फणिनः सर्पस्य दैन्यम् शोच्यत्वम् आश्रितः। अत्र फणिनिष्ठदैन्यस्य पाशे असम्भवात् दैन्यमिव दैन्यमिति कल्पनात् असम्भवद्वस्तुसम्बन्धो निदर्शनालङ्कारः। बेरस्य मनःशल्यम् शंसतीव पराभवम् अपविद्धगदो बाहुः भग्नशाख इव द्रुमः। कुबेरस्येति अपविद्धा त्यक्ता गदा येन सह अपविद्धगदः। अत एव भग्नशाखः द्रुमः इव स्थितः कुबेरस्य बाहुः मनःशल्यम्।
दुःखहेतुत्वात् मनसः शल्यप्रायत्वम् इत्यर्थः। पराभवम् शत्रुकृतमिति शेषः। शंसतीव कथयतीव लक्षणया अनुमापयतीत्यर्थः। बाहौ मुख्यकथनस्य असम्भवात् इव शब्दोऽप्यत एव। यमोऽपि विलिखन् भूमिम् दण्डेनास्तमितत्विषा कुरुतेऽस्मिन्नमोघेऽपि निर्वाणालातलाघवम्। यम इति अस्तम् नाशम् इताः प्राप्ताः। अस्तमिति मकारान्तम् अव्ययम्। तस्य द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति समासः। अस्तमिताः त्विषः यस्य तेन निस्तेजस्केन दण्डेन यमोऽपि भूमिम् विलिखन् अमोघेऽपि प्रागिति भावः। अस्मिन् दण्डे निर्वाणालातस्य शान्तोल्मुखस्य। अलातम् नाम भूलेखन शलाका तस्य यल्लाघवम् क्लैब्यम् तत्कुरुते। अलातमुल्मुखम् ज्ञेयम् इति हलायुधः। निर्वाणोवाते इति निपातनात् निष्ठानत्वम्। अत्रापि लाघवमिव लाघवमिति कल्पनात् निदर्शनालङ्कारः। अमी च कथमादित्याः प्रतापक्षतिशीतलाः चित्रन्यस्ता इव गताः प्रकामालोकनीयताम्। अमी इति प्रतापक्षत्या तेजसाम् क्षयेण शीतलाः अमी आदित्याश्च। द्वादशेति शेषः। कथम् केन हेतुना इत्यर्थः। चित्रन्यस्ताः चित्रलिखिताः इव। प्रकामम् अत्यन्तम् आलोकनीयताम् दृश्यताम् गताः प्राप्ताः। पर्याकुलत्वात् मरुताम् वेगभङ्गोऽनुमीयते अम्भसाम् ओघसंरोधः प्रतीपगमनादिव। पर्याकुलेति मरुताम् वायूनाम् सप्तसत्तानामिति शेषः। पर्याकुलत्वात् स्खलितगतित्वाद्धेतोः वेगस्य भङ्गः अम्भसाम् जलानाम् प्रतीपगमनात् उत्तानावरोहादित्यर्थः। ओघस्य संरोधः प्रवाहप्रतिबन्ध इव अनुमीयते। आवर्जितजटामौली विलम्बिशशिकोटयः रुद्राणामपि मूर्धानः क्षतहुङ्कारशंसिनः। आवर्जितेति आवर्जितेषु परिभवदुःखावनम्रेषु जटानाम् मौलिषु जटाजूटेषु विलम्बिन्यः स्रंसिन्यः शशिकोटयः चन्द्ररेखाः येषाम् ते तथोक्ताः। रुद्राणाम् अपि एकादशानामिति शेषः। मूर्धानः क्षतम् हुङ्कारम् शंसन्तीति तथोक्ताः। हुङ्कारक्षत्यनुमापकाः इत्यर्थः। हुङ्कारशस्त्रा हि रुद्राः इति भावः। लब्धप्रतिष्ठाः प्रथमम् यूयम् किम् बलवत्तरैः अपवादैरिवोत्सर्गाः कृतव्या वृत्तयः परैः। लब्धेति प्रथमम् पूर्वम् लब्धप्रतिष्ठाः लब्धस्थितयः लब्धावकाशाः इत्यन्यत्र। यूयम् बलवत्तरैः पौरुषातिरेकात् प्रबलतरैः निरवकाशैः इत्यपरत्र। परैः शत्रुभिः उत्सर्गाः सामान्यशास्त्राणि मा हिंस्यात् इत्येवमादीनि। अपोद्यन्ते एभिः इत्यपवादैः
गामालभेत इत्यादिभिः विशेषशास्त्रैरिव किं कृतव्यावृत्तयः कृतप्रतिष्ठाभङ्गाः कृतविषयसङ्कोचरूपबाधाः इत्यन्यत्र विषयसङ्कोच एव बाधः इत्याचार्याः निषेधशास्त्रस्य वैदिकहिंसापरिहारेण लौकिकमात्रे व्यवस्थापनात् विषयसङ्कोच इत्यलम् अतिगहनावगाहनेन तद्ब्रूतवत्साः किमितः प्रार्थयध्वं समागताः मयि सृष्टिर्हि लोकानां रक्षायुष्मास्वस्थिता। तदिति तत्तस्मात् कारणात् हे वत्साः पुत्रकाः वत्सस्त्वर्भकपुत्राद्योः वर्षे वत्सन्तु वक्षसि इति विश्वः स्वयं पितामहत्वात् वत्साः इत्यामन्त्रयते सम्भूय आगताः समागताः इतो मत्तः किम् प्रार्थयध्वम् किमिच्छतेत्यर्थः ब्रूत लोकरक्षणे यूयमेव कर्तार इत्याह मयि लोकानां सृष्टिः हि रक्षा युष्मासु अवस्थिता अतः तदर्थमपि नास्ति मदपेक्षा इत्यर्थः। ततो मन्दानिलोद्धूत कमलाकरशोभिना गुरुं नेत्रसहस्रेण नोदयामास वासवः। तत इति ततः भगवत्प्रश्नानन्तरं वासवः इन्द्रः गुरुं बृहस्पतिं गुरुगीष्पतिपित्राद्यौ इत्यमरः मन्दानिलोद्धूतः यः कमलाकरः स इव शोभते इति तेन तथोक्तेन नेत्राणां सहस्रेण नोदयामास प्रेरयामास। सहस्रग्रहणम् आस्थातिशयार्थम् अनिमेषाणाम् अपि प्रयत्नवशात् अक्षिस्पन्दः न विरुध्यते। सद्विनेत्रं हरेश्चक्षुः सहस्रनयनाधिकम् वाचस्पतिरुवाचेदम् प्राञ्जलिर्जलजासनम्। स इति हरेः इन्द्रस्य इन्द्रो दुष्यवनो हरिः इति हलायुधः सहस्रात् नयनेभ्यः अधिकम् सहस्रनयनाधिकम् तदगोचरदर्शित्वादिति भावः। द्वे नेत्रे यस्य तत् द्विनेत्रम् प्रसिद्धात् चक्षुषोऽयम् विशेष इत्यर्थः। चक्षुः चक्षुर्भूतः चक्षुष्ट्वारोपस्य प्रकृतोपयोगात् परिणामालङ्कारः। सः वाचस्पतिः कस्कादित्वात् अलुक्सत्वे षष्ठ्याः पतिपुत्र इत्यादिना सत्वमिति स्वामी तन्न छन्दोविषयत्वात् प्राञ्जलिः सन् जलजासनम् ब्रह्माणम् इदम् उवाच। एवं यदाथ भगवन् आमृष्टम् नः परैः पदम् प्रत्येकम् विनियुक्तात्मा कथं न ज्ञास्यसि प्रभो। एवमिति हे भगवन् षड्गुणैश्वर्यसम्पन्न यदात्थ कृतव्यावृत्तयः परैः इति यद्ब्रवीषि ब्रुवः पञ्चानाम् इत्यादिना आहादेशः वर्तमानसामीप्ये वर्तमानवद्वा इति वर्तमानप्रयोगः वामनस्तु भ्रान्तोऽयम् प्रयोग इत्याह। आहेति भूते नलन्तभ्रमवदिति आहेत्युपलक्षणम् तदेवम् सत्यम् नः अस्माकम् पदम् अधिकारः परैः शत्रुभिः आमृष्टम् आक्षिप्तम्। हे प्रभो प्रत्येकम् प्रतिपुरुषम् विनियुक्तात्मा प्रवेशितस्वरूपः सर्वान्तर्यामीत्यर्थः।
कथं न ज्ञास्यसि न वेत्सि वर्तमानेऽपि वचनभङ्ग्या भविष्यन्निर्देशः प्रसिद्धः अभह्नवे ज्ञः अकर्मकाच्च इत्यात्मनेपदविकल्पः भवल्लब्धवरो दीर्णः तारकाख्यो महासुरः उपप्लवाय लोकानां धूमकेतुरिवोत्थितः भवदिति भवतः त्वत्तः लब्धेन वरेण उदीर्णः उद्धतः तारकः इत्याख्या नामधेयम् यस्य सः तारकाख्यः महान् असुरः महासुरः सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः इति तत्पुरुषः धूमकेतुः उत्पातविशेष इव लोकानाम् उपप्लवाय उपद्रवाय उत्थितः उत्पन्नः पुरे तावन्तमेवास्य तनोति रविरातपम् दीर्घिका कमलोन्मेषः यावन्मात्रेण साध्यते पुर इति अस्य तारकस्य पुरे रविः सूर्यः तावन्मात्रमेव आतपम् तनोति यावन्मात्रेण यावतैव यावती मात्रा मितिः यस्य यावन्मात्रम् तेन वा अल्पपरिमाणेनेत्यर्थः मात्रा परिच्छदे अल्पे च परिमाणे सा मात्रम् कार्त्स्न्येवधारणे इत्यमरः दीर्घिकासु क्रीडावापीषु कमलानाम् उन्मेषः विकासः साध्यते निष्पाद्यते कठोरकिरणोऽपि मन्दोष्णः सन्नेव तद्भीत्या पुरे प्रकाशत इत्यभिप्रायः सर्वाभिः सर्वदा चन्द्रः तम् कलाभिर्निषेवते नादत्ते केवलाम् लेखाम् हरचूडामणीकृताम् सर्वाभिरिति चन्द्रः तम् तारकम् सर्वदा कृष्णपक्षेऽपीत्यर्थः सर्वाभिः कलाभिः निषेवते कला तु षोडशो भागः इत्यमरः केवलाम् हरचूडामणीकृताम् शिवशिरोमणीकृताम् लेखाम् नादत्ते न गृह्णाति व्यावृत्तगतिरुद्याने कुसुमस्तेयसाध्वसात् न वाति वायुस्तत्पार्श्वे तालवृन्तानिलाधिकम् व्यावृत्तेति वायुः स्तेनस्य भावः कर्म वा स्तेयम् चौर्यम् स्तेनाद्यन्नलोपश्च इति यत्प्रत्ययो नलोपश्च कुसुमानाम् स्तेयम् तस्मात् स्तेयाभियोगात् दण्डाद्वा साध्वसम् भयम् तस्माद्धेतोः उद्याने व्यावृत्तगतिः निवृत्तोद्यानसञ्चारः सन्नित्यर्थः सापेक्षत्वेऽपि गमकत्वात् समासः तत्पार्श्वे तत्समीपे तालस्य वृन्तैः उद्ग्रथ्यते तालस्येव वृन्तमस्येति वा तालवृन्तम् तस्य अनिलात् व्यजनसञ्चारपवनात् अधिकम् यथा तथा न वाति व्यजनम् तालवृन्तकम् इत्यमरः पर्यायसेवामुत्सृज्य पुष्पसम्भारतत्पराः उद्यानपालसामान्यम् ऋतवस्तमुपासते पर्यायेति ऋतवः षड्वसन्तादयः पर्यायसेवाम् क्रमसेवाम् उत्सृज्य पुष्पाणाम् सम्भारे सङ्ग्रहे तत्पराः आसक्ताः सन्तः इत्यर्थः तत्परे प्रसितासक्तौ इत्यमरः
उद्यानपालैः उद्यानाधिकृतैः सामान्यम् साधारणम् यथा भवति तथा तम् तारकम् उपासते सेवन्ते। शीतोष्णादिदोषप्रकाशनम् तु दूरापास्तमित्यर्थः। तस्योपायनयोग्यानि रत्नानि सरिताम् पतिः कथमप्यम्भसामन्तः आनिष्पत्तेः प्रतीक्षते। तस्येति सरिताम् पतिः समुद्रः तस्य तारकस्य उपायनानाम् प्राभृतानाम् योग्यानि। प्राभृतम् तु प्रदेशनम् उपायनम् इत्यमरः। रत्नानि अम्भसाम् अन्तरा निष्पत्तेः परिपाकपर्यन्तम् विकल्पात् असमासः। कथमपि महता यत्नेन प्रतीक्षते। कदा वा परिपच्येरन् इति एकाग्रेण पालयतीत्यर्थः। ज्वलन्मणिशिखाश्चैनम् वासुकिप्रमुखा निशि स्थिरप्रदीपताम् एत्य भुजङ्गाः पर्युपासते। ज्वलदिति किञ्चेति चार्थः। ज्वलन्त्यः मणीनाम् शिरोरत्नानाम् शिखाः ज्वालाः येषान्ते वासुकिप्रमुखाः भुजङ्गाः सर्पाः सिद्धाश्च ध्वन्यन्ते। भुजङ्गः सिद्धसर्पयोः इत्यमरः। निशि स्थिरप्रदीपताम् अनिर्वाणदीपत्वम् एत्य एनम् तारकम् पर्युपासते परिवृत्य सेवन्ते। तत्कृतानुग्रहापेक्षी तम् मुहुर्दूतहारितैः अनुकूलयतीन्द्रोऽपि कल्पद्रुमविभूषणैः। तत्कृतेति इन्द्रोऽपि तेन तारकेण कृतम् तत्कृतम् अनुग्रहम् प्रसादम् अपेक्षते इति तथोक्तः सन् मुहुः दूतहारितैः दूतप्रापितैः कल्पद्रुमाणाम् विभूषणैः तत्प्रसूनैरित्यर्थः। तम् तारकम् अनुकूलयति अनुकूलम् करोति। इत्थमाराध्यमानोऽपि क्लिश्नाति भुवनत्रयम् शाम्येत्प्रत्यपकारेण नोपकारेण दुर्जनः। इत्थमिति इत्थम् उक्तप्रकारेण रविशशिपवनोदधिभुजङ्ग सुरेन्द्रैः आराध्यमानः अपि भुवनत्रयम् क्लिश्नाति पीडयति। तथा हि दुर्जनः प्रत्यपकारेण प्रतीकारेणैव शाम्येत् शान्तो भवेत्। उपकारेण तु न शाम्येत् प्रत्युत प्रकुप्यतीति भावः। तेनामरवधूहस्तैः सदयालूनपल्लवाः अभिज्ञाश्छेदपातानाम् क्रियन्ते नन्दनद्रुमाः। तेनेति तेन तारकेण अमरवधूहस्तैः सुकुमारैरिति भावः। तैरपि सदयम् आलूनाः अवतंसार्थम् छिन्नाः पल्लवाः येषाम् ते नन्दनद्रुमाः। छेदाश्च पाताश्च छेदपाताः तेषाम् अभिजानन्तीत्यभिज्ञाः। कृद्योगात् कर्मणि षष्ठी क्रियन्ते। वीज्यते सहि संसुप्तः श्वाससाधारणानिलैः चामरैः सुरवन्दीनाम् बाष्पसीकरवर्षिभिः। वीज्यत इति हि यस्मात् कारणात् स तारकः संसुप्तः सन् श्वाससाधारणः निश्वाससमानः अनिलः येषाम् तैः
ततोऽपि आधिक्ये निद्राभङ्गभयादिति भावः बाष्पशीकरवर्षिभिः तासाम् स्त्रीणाम् रोदनस्य अयम् अवसर इति भावः सुरबन्दीनाम् सुरप्रग्रहस्त्रीणाम् सम्बन्धिभिः प्रग्रहापग्रहौ बन्द्याम् इत्यमरः चामरैः वीज्यते उत्पाट्य मेरुशृङ्गाणि क्षुण्णानि हरिताङ्कुरैः आक्रीडपर्वतास्तेन कल्पितास्वेषु वेश्मसु उत्पाट्येति तेन तारकेण हरिताम् सूर्याश्वानाम् हरित्सूर्ये च सूर्याश्वे वर्णे च हरिते दिशि इति विश्वः खुरैः शफैः क्षुण्णानि चूर्णितानि एतेन तेषाम् अत्यौन्नत्यम् सूचितम् मेरुशृङ्गाणि उत्पाट्य स्वेषु वेश्मसु वेश्मस्विति बहुवचनेन अस्य भुवनत्रयनिवासः सूचितः आक्रीडन्ते एषु आक्रीडाः ते च ते पर्वताः कल्पिताः कृताः मन्दाकिन्याः पयःशेषम् दिग्वारणमदाविलम् हेमाम्भोरुहसस्यानाम् तद्वाप्यो धाम साम्प्रतम् मन्दाकिन्या इति साम्प्रतम् सम्प्रति मन्दाकिन्याः भागीरथ्याः दिग्वारणानाम् दिग्गजानाम् मदैः आविलम् कलुषम् पयः जलमेव शिष्यत इति शेषम् शिष्टम् कर्मणि अण्प्रत्ययः त्रिष्वन्यत्रोपयुज्यते इति नपुंसकत्वम् तर्हि कनककमलानि क्व गतानीत्याह हेमेति हेमाम्भोरुहाण्येव सस्यानि तेषाम् तु तस्य वाप्यः तद्वाप्यः एव धाम स्थानम् सर्वाण्यपि उत्पाट्य स्वदीर्घिकास्वेव प्रतिरोपितवान् इत्यर्थः भुवनालोकनप्रीतिः स्वर्गिभिर्नानुभूयते खिलीभूते विमानानाम् तदापातभयात्पथि भुवनेति तस्य तारकस्य आपातात् समापत्तेः भयात् विमानानाम् पथि खिलीभूते अप्रहतीभूते सति द्वे खिलाप्रहते समे इत्यमरः स्वर्गिभिः देवैः भुवनानाम् आलोकने प्रीतिः नानुभूयते यज्वभिः सम्भृतम् हव्यम् विततेष्वध्वरेषु सः जातवेदो मुखात् मायी मिषताम् आच्छिनत्तिनः यज्वभिरिति यज्वभिः विधिवत् इष्टवद्भिः यज्वा तु विधिनेष्टवान् इत्यमरः सुययोर्ङ्वनिप् इति ङ्वनिप्रत्ययः विततेषु अध्वरेषु यज्ञेषु सम्भृतम् दत्तम् हव्यम् हविः मायी मायावी विरिह्यादित्वात् इनिप्रत्ययः सः तारकः नः अस्माकम् मिषताम् पश्यताम् पश्यत्सु सत्स्वित्यर्थः षष्ठीचानादरे इति षष्ठी जातवेदाः वह्निरेव मुखम् तस्मात् जातवेदो मुखात् आच्छिनत्ति आक्षिप्य गृह्णातीत्यर्थः उच्चैः उच्चैश्रवास्तेन हयरत्नमहारि च देहबद्धमिवेन्द्रस्य चिरकालार्जितम् यशः उच्चैरिति किञ्चेति चार्थः तेन तारकेण
उच्चैः उन्नतः उच्चैश्रवाः नाम हयः रत्नम् इव हयरत्नम् अश्वश्रेष्ठः रत्नम् श्रेष्ठे मणावपि इति विश्वः अस्य शुभ्रत्वात् उत्प्रेक्षते देहबद्धम् बद्धदेहम् मूर्तिमदित्यर्थः आहिताग्न्यादित्वात् निष्ठायाः परनिपातः चिरकालार्जितम् इन्द्रस्य यशः इव अहारि अपहृतम् तस्मिन्नुपायाः सर्वे नः क्रूरे प्रतिहतक्रियाः वीर्यवन्त्यौषधानीव विकारे सान्निपातिके तस्मिन्निति क्रूरे घातुके नृशंसो घातुकः क्रूरः इत्यमरः तस्मिन् असुरे नः अस्माकम् सर्वे उपायाः सन्निपातदोषत्रयस्य प्रकोपजे सान्निपातिके विकारे ज्वरादौ सन्निपाताच्च इति वक्तव्यात् ठक् वीर्यवन्ति सारवन्ति औषधानीव प्रतिहतक्रियाः विफलप्रयोगाः भवन्ति जयाशा यत्र चास्माकम् प्रतिघातोत्थितार्चिषा हरिचक्रेण तेनास्य कण्ठे निष्कमिवार्पितम् जयासेति किञ्चेति चार्थः नूनम् अनेन हरिचक्रेण वयम् जेष्याम इति यत्र हरिचक्रे अस्माकम् जयाशा विजयाशंसा आसीदिति शेषः प्रतिघातेन प्रतिहत्या उत्थितार्चिषा उद्गततेजसा तेन हरिचक्रेण विष्णोः सुदर्शनेन अस्य तारकस्य कण्ठे निष्कम् उरोभूषणम् अर्पितमिव इत्युत्प्रेक्षा स्वयमेव निष्कमिव स्थितमित्यर्थः तारकशिरश्छेदाय हरिणा चक्रम् त्यक्तम् तदपि नष्टशक्ति जातमिति भावः साष्टे शते सुवर्णानाम् हेम्नि उरोभूषणे पले दीनारेऽपि च निष्कोस्त्री इत्यमरः तदीयास्तोयदेष्वद्य पुष्करावर्तकादिषु अभ्यस्यन्ति तटाघातम् निर्जितैरावतागजाः तदीया इति अद्य सम्प्रति निर्जितः ऐरावतः यैस्ते तथोक्ताः तस्य तारकस्य इमे तदीयाः गजाः पुष्कराश्च आवर्तकाश्च नामादयः येषाम् तेषु तोयदेषु मेघेषु तटाघातम् वप्रक्रीडाम् अभ्यस्यन्ति तदिच्छामो विभो स्रष्टुम् सेनान्यम् तस्य शान्तये कर्मबन्धच्छिदम् धर्मम् भवस्येव मुमुक्षवः तदिति तत् तस्मात् कारणात् हे विभो स्वामिन् मोक्तुम् भवम् त्यक्तुम् इच्छवः मुमुक्षवः विरक्ताः भवस्य संसारस्य शान्तये निवृत्तये कर्मैव बन्धः तम् छिनत्तीति कर्मबन्धच्छित्तम् धर्मम् इव आत्मज्ञानहेतुभूतमिति शेषः तमेव विदित्वा अतिमृत्युमेति इति ज्ञानादेव मुक्तिः तस्य तारकस्य शान्तये नाशाय सेनाम् नयतीति सेनानीः चमूपतिः सत्सूद्विष इत्यादिना क्विप् तम् सेनान्यम् कञ्चित् स्रष्टुमिच्छामः वयमिति शेषः गोप्
गोप्तारम् सुरसैन्यानाम् यम् पुरस्कृत्य गोत्रभित् प्रत्यानेष्यति शत्रुभ्यः बन्दीमिव जयश्रियम्। गोप्तारमिति सुरसैन्यानाम् देवतासेनानाम् गोप्तारम् रक्षितारम् यम् सेनान्यम् पुरस्कृत्य पुरोधाय पुरोव्ययम् इति गतित्वात् नमस्पुरसोर्गत्योः इति सकारः। गाम् पृथ्वीम् त्रायन्त इति गोत्राः तान् भिनत्तीति गोत्रभित् इन्द्रः। जयश्रियम् बन्दीमिव बन्दीकृताम् स्त्रियमिव शत्रुभ्यः सकाशात् प्रत्यानेष्यति प्रत्याहरिष्यति तम् स्रष्टुमिति पूर्वेण सम्बन्धः। वचस्यवसिते तस्मिन् ससर्ज गिरमात्मभूः गर्जितानन्तराम् वृष्टिम् सौभाग्येन जिगायसा। वचसीति तस्मिन् बार्हस्पत्ये वचसि अवसिते परिसमाप्ते सति आत्मभूः ब्रह्मा गिरम् वाचम् ससर्ज जगादेत्यर्थः। सा गीः सौभाग्येन मनोहरत्वेन हृद्भगसिन्ध्वन्ते पूर्वपदस्य च इत्युभयपदवृद्धिः। गर्जितात् गर्जितस्य वा अनन्तराम् प्रवृत्ताम् वृष्टिम् जिगाय जितवती। गर्जितपरत्वात् वृष्टेरिव तद्विज्ञापनफलत्वात् गिरः सुभगत्वमिति भावः। सम्पत्स्यते वः कामोऽयम् कालः कश्चित् प्रतीक्ष्यताम् न त्वस्य सिद्धौ यास्यामि सर्गव्यापारमात्मना। सम्पत्स्यत इति अयम् वः युष्माकम् कामः मनोरथः सेनानीरूपः सम्पत्स्यते सेत्स्यति कश्चित् कियानपि कालः प्रतीक्ष्यताम् तु किन्तु तस्य सेनान्यः सिद्धौ विषये आत्मना स्वयं सर्गः सृष्टिरेव व्यापारः तम् न यास्यामि नाहम् स्रक्ष्यामीत्यर्थः। इतः सदैत्यः प्राप्तश्रीः नेत एवार्हति क्षयम् विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुमसाम्प्रतम्। इत इति इतः मत्तः एव प्राप्तश्रीः लब्धोदयः सः दैत्यः तारकासुरः इतः मत्तः एव क्षयम् नाशम् नार्हति। तथा हि अन्यो वृक्षस्तावत् आस्ताम् विषस्य वृक्षः विषवृक्षोऽपि संवर्ध्य कुतश्चित् कारणात् सम्यक् वर्धयित्वा स्वयं छेत्तुम् असाम्प्रतम् अनर्हः। असाम्प्रतमित्यनेन निपातेन अभिहितत्वात् वृक्ष इति द्वितीयान्तो न भवति अनभिहिते कर्मणि द्वितीयाभिधानात्। यथाह वामनः निपातेनापि अभिहिते कर्मणि न विभक्तिः परिगणनस्य प्रायिकत्वात् इति। वृतम् तेनेदमेव प्राक् मया चास्मै प्रतिश्रुतम् वरेण शमितम् लोकान् अलम् दग्धुम् हि तत्तपः। वृत्तमिति प्राक् पूर्वम् तेन असुरेण इदमेव देवैः अवध्यत्वम् एव वृतम् प्रार्थितम् मया च अस्मै तारकाय प्रतिश्रुतम् प्रतिज्ञातम्।
प्रत्याङ्भ्याम् श्रुवः पूर्वस्य कर्ता इति सम्प्रदानत्वात् चतुर्थी। कर्तव्यम् चैतत् इत्याह। लोकान् दग्धुम् अलम् शक्तम् पर्याप्तिवचनेष्वलमर्थेषु इति तुमुन् प्रत्ययः। तस्य तपः तत्तपः वरेण वरदानेन शमितम् हि मयेति शेषः। संयुगे साम्युगीनं तम् उद्यन्तं प्रसहेतकः अंशादृते निषिक्तस्य नीललोहितरेतसः। संयुग इति संयुगे युद्धे उद्यतम् व्याप्रियमाणम्। संयुगे साधुम् साम्युगीनम्। प्रतिजनादिभ्यः खञ् इति खञ् प्रत्ययः। तम् तारकम् निषिक्तस्य क्वचित् क्षेत्रे क्षरितस्य। नीलः कण्ठे लोहितश्च केशेष्विति नीललोहितः इति पुराणम् इति स्वामी। तस्य नीललोहितस्य धूर्जटेः रेतसः शुक्रस्य अंशादृते अंशम् विना अन्यः कः प्रसहेत अभिभवेत्। प्रसहनम् अभिभवः इति वृत्तिकारः। स हि देवः परम् ज्योतिः तमः पारे व्यवस्थितम् परिच्छिन्न प्रभावर्धिः न मया न च विष्णुना। स इति स देवः नीललोहितः तमसः पारे परतः व्यवस्थितम् तमोगुणातीतम् परम् ज्योतिः परमात्मा हि। अतएव मया परिच्छिन्नप्रभावर्धिः अवगाढमहिमातिशयः न भवति। तथा विष्णुना च न। अतः तस्य असाध्यम् नास्तीत्यर्थः। सम्प्रति तदंशोत्पत्तौ उपायम् दर्शयति। उमारूपेण ते यूयम् संयमस्तिमितम् मनः शम्भोर्यतध्वमाक्रष्टुम् अयस्कान्तेन लोहवत्। उमेति ते कार्यार्थिनः यूयम् संयमस्तिमितम् समाधिनिश्चलम् शम्भोः मनः उमारूपेण उमासौन्दर्येण। रूपम् स्वभावे सौन्दर्ये नाणके पशुशब्दयोः ग्रन्थावृत्तौ नाटकादौ आकारश्लोकयोरपि इति विश्वः। अयस्कान्तेन मणिविशेषेण कस्कादिषु च इति सकारः। लोहवत् अयोधातुम् इव तेन तुल्यम् क्रिया चेद्वतिः इति वतिप्रत्ययो मृग्यः। आक्रष्टुम् आहर्तुम् यतध्वम् उद्युक्ता भवत। उभे एव क्षमे वोढुम् उभयोर्बीजमाहितम् सा वा शम्भोः तदीया वा मूर्तिर्जलमयी मम। उभे इति उभयोः शम्भोः मम च आहितम् निषिक्तम् बीजम् तेजः ओढुम् सोढुम् सा वा उमा शम्भोः अष्टमूर्तेः तस्य इयम् तदीया जलमयी मूर्तिर्वा मम। उभे एव क्षमे न तृतीयेत्यर्थः। वा शब्दो द्वन्द्वार्थे न तु अन्यार्थे। एतदेव उदाहृत्य इत्थमेव व्याख्यातम् गणव्याख्याने। अत्र दीपकालङ्कारः प्राकरणिकयोः उमामहेश्वरप्राकरणिकयोः ब्रह्मजलमूर्त्योश्च औपम्यस्य गम्यत्वात्। यथाह भोजराजः प्रस्तुतानाम् अप्रस्तुतानाम् च
औपम्यस्य गम्यत्वे दीपकम् इति न चेयम् तुल्ययोगिता तस्याः केवलप्रस्तुतविषयत्वेन केवलाप्रस्तुतविषयत्वेन च उत्थानात् इति तस्यात्मा शितिकण्ठस्य सैनापत्यमुपेत्यवः मोक्ष्यते सुरवन्दीनां वेणीर्वीर्यविभूतिभिः तस्येति तस्य शितिकण्ठस्य अष्टमूर्तेः आत्मा पुत्र इत्यर्थः आत्मा वै पुत्रनामासि इति श्रुतेः वः युष्माकम् सेनापतेः भावः सैनापत्यम् पत्यन्तपुरोहितादिभ्यो यक् इति यक् प्रत्ययः उपेत्य प्राप्य वीर्यविभूतिभिः शौर्यसम्पत्तिभिः सुरबन्दीनाम् वेणीः मोक्ष्यते विस्रंसयिष्यति तारकासुरम् हनिष्यतीति भावः इति व्याहृत्य विबुधान् विश्वयोनिस्तिरो दधे मनस्याहितकर्तव्याः तेऽपि देवा दिवं ययुः इति विश्वस्य योनिः कारणम् योनिः स्त्रीणाम् भगस्थाने कारणे तान्त्रिके पणे इति वैजयन्ती विबुधान् सुरान् इति व्याहृत्य अभिधाय तिरोदधे अन्तर्हितवान् ते देवा अपि मनसि आहितम् कर्तव्यम् यैस्ते तथोक्ताः सन्तः दिवम् स्वर्गम् ययुः प्रापुः तत्र निश्चित्य कन्दर्पम् अगमत्पाकशासनः मनसा कार्यसंसिद्धौ त्वरा द्विगुणरंहसा तत्रेति पाको नाम कश्चिदसुरः तस्य शासनः इन्द्रः तत्र हरचित्ताकर्षणकृत्ये कन्दर्पम् निश्चित्य साधकत्वेनेति शेषः कार्यसंसिद्धौ त्वरया औत्सुक्येन द्वौ गुणौ यस्य तद् द्विगुणम् द्विरावृत्तम् रंहो वेगो यस्य तेन तथोक्तेन गुणस्तु वृत्तिशब्दादिज्येन्द्रिय अमुख्यतन्तुषु इति वैजयन्ती मनसा अगमत् सस्मारेत्यर्थः गमेर्लुङ् लृदित्वात् श्लेः अनादेशः अथ स ललितयोषिद्भ्रूलता चारुशृङ्गम् रतिवलयपदाङ्के चापमासज्य कण्ठे सहचरमधुहस्तन्यस्तचूताङ्कुरास्त्रः शतमखमुपतस्थे प्राञ्जलिः पुष्पधन्वा अथेति अथ स्मरणानन्तरम् सः स्मृतः इत्यर्थः पुष्पम् धनुः यस्य सः पुष्पधन्वा कामः वा संज्ञायाम् इत्यनङ् ललितम् त्रिषु सुन्दरम् इत्यमरः ललितायाः सुन्दर्याः योषितः भ्रुवौ लते इव चारुणी शृङ्गे कोटी यस्य तत्तथोक्तम् चापम् रतिस्मरप्रिया इत्यमरः तस्याः वलयपदानि कङ्कणस्थानानि अङ्कः चिह्नम् यस्य सः तथोक्ते कण्ठे आसज्य लगयित्वा चापकण्ठविशेषणाभ्याम् शृङ्गारैकनिधेः त्रिभुवनैकवीरस्य शृङ्गारवीरोपकरणेषु तुल्यरसत्वम् व्यज्यते सहचरस्य सख्युः मधोः वसन्तस्य हस्ते न्यस्तम् चूताङ्कुरम् एव अस्त्रम् यस्य सः तथोक्तः प्राञ्जलिः कृताञ्जलिः सन् शतमखम् इन्द्रम्
उपतस्थे संगतवान् संगतिकरणार्थात् आत्मनेपदम् अत्र स्वभावोक्तिः स्वभावोक्तिरसौचारु यथावद्वस्तुवर्णनम् इति मालिनीवृत्तमेतत् ननमययुतेयम् मालिनी भोगिलोकैः इति लक्षणात् इति श्रीमन्महामहोपाध्याय कोलाचल मल्लिनाथसूरि विरचितया सञ्जीविनी समाख्यया व्याख्यया समेतः श्रीकालिदासकृतौ कुमारसम्भवे महाकाव्ये ब्रह्मसाक्षात्कारो नाम द्वितीयः सर्गः।